ओम नमो भगवते वासुदेवाय। ओम नमो नारायणाय। अथ श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे सप्तमोऽध्यायः। शौनक उवाच। निर्गते नारदे सूत भगवान् बादरायणः श्रुतवांस्तदभिप्रेतं ततः किमकरोद्विभुः। सूत उवाच। ब्रह्मनद्यां सरस्वत्याम् आश्रमः पश्चिमे तटे शम्याप्रास इति प्रोक्त ऋषीणां सत्रवर्धनः। तस्मिन् स्व आश्रमे व्यासो बदरीषण्डमण्डिते आसीनोपवुपस्पृश्य प्रणिदध्यौ मनस्वयं भक्तियोगेन मनसि सम्यक् प्रणिहिते मले। अपश्यत्पुरुषं पूर्णं मायाञ्च तदुपाश्रयां यया सम्मोहितो जीव आत्मानं त्रिगुणात्मकं परोऽपि मनुतेनर्थं तत्कृतं चाभिपद्यते। अनर्थोपशमं साक्षात् भक्तियोगमधोक्षजे लोकस्याजानतो विद्वान् चक्रे सात्वतसंहितां यस्यां वै श्रूयमाणायां कृष्णे परमपूरुषे भक्तिरुत्पद्यते पुंसः शोकमोहभयापहा। ससंहितां भागवतीं कृत्वानुक्रम्य चात्मजं शुकमध्यापयामास निवृत्तिनिरतं मुनिः। शौनक उवाच। स वै निवृत्तिनिरतः सर्वत्रोपेक्षको मुनिः कस्य वा बृहतीमेताम् आत्मा रामः समभ्यसत्। सूत उवाच। आत्मा रामाश्च मुनयो निर्ग्रन्था अप्युरुक्रमे कुर्वन्त्यहैतुकीं भक्तिम् इत्थं भूतगुणो हरिः। हरेर्गुणाक्षिप्तमतिः भगवान् बादरायणिः अध्यगान् महदाख्यानं नित्यं विष्णुजनप्रियः। परीक्षितोऽथ राजर्षेः जन्मकर्मविलापनं संस्थां च पाण्डुपुत्राणां वक्ष्ये कृष्णकथोदयम्। यदा मृधे कौरवसृञ्जयानां वीरेष्वथो वीरगतिं गतेषु वृकोदरा विद्धगदाभिवर्ष भग्नोरुदण्डे धृतराष्ट्रपुत्रे भर्तुः प्रियं द्रौणिरिति स्म पश्यन् कृष्णासुतानां स्वपतां शिरांसि उपाहरद्विप्रियमेव तस्य जुगुप्सितं कर्म विगर्हयन्ति। माता शिशूनां निधनं सुतानां निशम्य घोरं परितप्यमाना तदा रुदद्बाष्पकलाकुलाक्षी तां सात्वयन्नाह किरीटमाली। तदा शुचस्ते प्रमृजामि भद्रे यद्ब्रह्मबन्धोः शिरादतायिनः गाण्डीवमुक्तैर्विशिखैरुपाहरे त्वाक्रम्य यत्स्नास्यसि दग्धपुत्र इति प्रियां वल्गुविचित्रजल्पैः ससान्त्वयित्वाच्युतमित्रसूतः। अन्वाद्रवद्दंशितवुग्रधन्वा कपिध्वजो गुरुपुत्रं रथेन तमापतन्तं स विलक्ष्य दूरात् कुमारहोद्विग्नमनारथेन पराद्रवत्प्राणपरीप्सुरुर्व्यां यावद्गमं रुद्रभयाद्यथार्कः। यदा शरणमात्मानम् ऐक्षतः श्रान्तवाजिनम् अस्त्रं ब्रह्मशिरो मेने आत्मत्राणं द्विजात्मजः अथोपस्पृश्य सलिलं सन्दधे तत्समाहितः। अजानन्नुपसंहारं प्राणकृच्छ उपस्थिते ततः प्रादुष्कृतं तेजः प्रचण्डं सर्वतो दिशं प्राणापदमभिप्रेक्ष्य विष्णुं जिष्णुरुवाचः। अर्जुन उवाच। कृष्ण कृष्ण महाबाहो भक्तानामभयङ्कर त्वमेको दह्यमानानाम् अपवर्गोऽसि संसृतेः त्वमाद्यः पुरुषः साक्षात् ईश्वरः प्रकृतेः परः
मायां व्युदस्य चिच्चख्या कैवल्ये स्थित आत्मनि स एव जीवलोकस्य मायामोहितचेतसः विधत्से स्वेन वीर्येण श्रेयो धर्मादिलक्षणम् तथायं चावतारस्ते भुवो भारजिहीर्षया स्वानां चानन्यभावानाम् अनुध्यानाय चासकृत् किमिदं स्वित्कुतो वेति देवदेव न वेद्म्यहम् सर्वतो मुखमायाति तेजः परमदारुणम् श्रीभगवानुवाच वेत्थेदं द्रोणपुत्रस्य ब्राह्ममस्त्रं प्रदर्शितम् नैवासो वेदसंहारं प्राणबाधवुपस्थिते न ह्यस्यान्यतमं किञ्चित् अस्त्रं प्रत्यवकर्षणं जह्यस्त्रतेज उन्नद्धम् अस्त्रज्ञोक्ष्यस्त्रतेजसा सूतो उवाच श्रुत्वा भगवता प्रोक्तं फाल्गुनः परवीरः स्पृष्ट्वा पस्तं परिक्रम्य ब्राह्मं ब्राह्माय संदधे संहत्यान्योन्यमुभयोः तेजसी शरसंवृते आवृत्य रोदसी खञ्च ववृधातेर्कवन्निवत् दृष्ट्वास्त्रतेजस्तु तयोः त्रीन् लोकान् प्रदहन् महत् दह्यमानाः प्रजाः सर्वाः सांवर्तकममं सत प्रजोपप्लवमालक्ष्य लोकव्यतिकरं च तं मतं च वासुदेवस्य सञ्जहारार्जुनोद्वयम् तत आसाद्य तरसा दारुणं गौतमीसुतं बबन्धामर्षतां राक्षः पशुं रशनया यथा शिबिराय निनीशन्तं रज्ज्वा बद्ध्वा रिपुं बलात् प्राहार्जुनं प्रकुपितो भगवानम्बुजे क्षणः मैनं पार्थार्हसि त्रातुं ब्रह्मबन्धुमिमं जहि योऽसावनागसः सुप्तान् अवधीन् निशिबालकान् मत्तं प्रमत्तमुन्मत्तं सुप्तं बालं स्त्रियं जडं प्रपन्नं विरथं भीतं न रिपुं हन्ति धर्मवित् स्वप्राणान् यः परप्राणैः प्रपुष्णात्यघृडः खलः तद्वधस्तस्य हि श्रेयो यद्दोषाद्यात्यधः पुमान् प्रतिश्रुतं च भवता पाञ्चाल्यै शृण्वतो मम आहरिष्ये शिरस्तस्य यस्ते मानिनि पुत्रः तदसौ वध्यतां पाप आतताय्यात्मबन्धुः भर्तुश्च विप्रियं वीर कृतवान् कुलपांसनः एवं परीक्षता धर्मं पार्थः कृष्णेन चोदितः नैच्छद्धन्तुं गुरुसुतं यद्यप्यात्महनं महान् अथोपेत्य स्वशिबिरं गोविन्दप्रियसारथिः न्यवेदयत्तं प्रियायै शोचन्त्या आत्मजान् हतान् तथा कृतं पशुवत्पाशबद्धम् अवाङ्मुखं कर्म जुगुप्सितेन निरीक्ष्य कृष्णापकृतं गुरोः सुतं वामस्वभावाकृपजाननाम च उवाच चासहन्त्यस्य बन्धनानयनं सती मुच्यतामेष ब्राह्मणो नितरां गुरुः सरहस्यो धनुर्वेदः सविसर्गोपसंयमः अस्त्रग्रामश्च भवता शिक्षितो यदनुग्रहात् स एष भगवान् द्रोणः प्रजारूपेण वर्तते तस्यात्मनोऽर्धं पत्न्यास्ते नान्वगाद्वीरसुः कृपी तद्धर्मज्ञमहाभाग भवद्भिर्गौरवङ्कुलं वृजिनं नार्हति प्राप्तुं पूज्यं वन्द्यमभीक्ष्णशः मारोदीदस्य जननी गौतमी पतिदेवता यथाहमृतवत्सार्ता रोदिम्यश्रुमुखी मुहुः यैः कोपितं ब्रह्मकुलं राजन्यैरजितात्मभिः तत्कुलं प्रदहत्याशु सानुबन्धं शुचार्पितं सूत उवाच धर्म्यं न्याय्यं सकरुणं निर्व्यलीकं समं महत् राजा धर्मसुतो राज्ञ्याः
प्रत्यनन्दद्वचो द्विजाः नकुलः सह देवश्च युजुधानो धनञ्जयः भगवान् देवकीपुत्रो ये चान्ये याश्च योषितः तत्राहामर्षितो भीमः तस्य श्रेयान् वधः स्मृतः प्रभर्तुर्नात्मनश्चार्थे योहन् सुप्तान् शिशून् वृथा निशम्य भीमगदितं द्रौपद्याश्च चतुर्भुजः आलोक्य वदनं सख्युः इदमाह हसन्निव श्रीकृष्ण उवाच ब्रह्मबन्धुर्न हन्तव्य आततायी वधार्हणः मयैवोभयमाम्नातं परिपाक्ष्यनुशासनं कुरु प्रतिश्रुतं सत्यं यत्तत्सान्त्वयता प्रियाम् प्रियं च भीमसेनस्य पाञ्चाल्या मह्यमेव च सूत उवाच अर्जुनः सहसा ज्ञाय हरेर्हार्दमथासिना मणिं जहारमूर्धन्यं द्विजस्य सह मूर्धजं विमुच्य रशनाबद्धं बालहत्याहतप्रभं तेजसा मणिनाहीनं शिबिरान्निरयापयत् वपनं द्रविणादानं स्थानान्निर्यापणं तथा एष हि ब्रह्मबन्धूनां वधो नान्योऽस्ति दैहिकः पुत्रशोकातुराः सर्वे पाण्डवाः सह कृष्णया स्वानां मृतानां यत्कृत्यं चक्रुर्निर्हरणादिकम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे सप्तमोऽध्यायः। सर्वं श्रीकृष्णदिव्यचरणारविन्दार्पणमस्तु। हरये नमः।